श्रीकनकधारास्तोत्रम्। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोलादिनी या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदर सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरनीलमये विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतामहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विसर्णे दुष्कर्मधर्मपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते साकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि। साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी। या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे। दुष्कर्म धर्मपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीं शेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी। या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहिता निगता गतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदर सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे। दुष्कर्म धर्मपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वामुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी या रत्नाकरमन्थनात् प्रकटिता विष्णो स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहिता निगता गतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदर सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतामहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विसर्णे दुष्कर्म धर्मपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते साकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीं शेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी। या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदर सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधारां अस्मिन्न किञ्चन विहङ्गशिशो विसर्णे। दुष्कर्म धर्मपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी। या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थिककनीनिकपक्षनेत्रम्। भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। बाह्यन्तरे मधुजितश्रितकौस्तुभेया। हारावलेव हरनीलमये विभाते। कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान्। माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमेक्षणार्धं। मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम्। अस्मिन्न किञ्चन विहङ्गशिशो विसर्णे। दुष्कर्मधर्मपनीय चिराय दूरं। नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द। दृष्टा त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां। पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते। शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै। तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै। पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै। नमोऽस्तु दुग्धोदधिजन्मभूत्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि। साम्राज्यदानि विभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि। मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः। सेवकस्य सकलार्थसम्पदः। सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते। धवलतमांसुगन्धमाल्यशोभे। भगवते हरिवल्लभे मनोज्ञे। त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट। सर्वाहिनी विमलचारुजलप्लुताङ्गीं। प्रातैर्नमामि जगतां जननीं शेष। लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे। त्वं करुणापूरतरिङ्गतैरपाङ्गे। अवलोकय माम किञ्चनानां। प्रथमं पात्रं कृतिमं दयायः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं। त्रये मयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो। भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी। चण्डासुतेजस्विनी। या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी या रत्नाकरमन्थनात् प्रकटिता विष्णो स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहिता निगता गतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरो दर्शहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे दुष्कर्म धर्मपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदर सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। वाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतामहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विसर्णे दुष्कर्म धर्मपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीं शेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तां रुधिराम्बरा हरिसखी या श्रीमनोल्लादिनी या रत्नाकरमन्थनात् प्रकटिता विष्णोस्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दिवरोदर सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिककनीनिकपक्षनेत्रं भूत्ये भवेन्मम भुजङ्गशयाङ्गनायः। बाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलेव हरनीलमये विभाते। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशो विसर्णे। दुष्कर्मधर्मपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया द्रयार्द दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवते गरुडध्वजसुन्दरी ते शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुणोत्तरूढे। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातैर्नमामि जगतां जननीं शेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरिङ्गतैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायः। स्तुवन्ति ये स्तुतिभिरमुभिरह्नं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः।